षण्मुखं पार्वतीपुत्रं क्रौञ्चशैलविमर्दनं देवसेनापतिं देवं स्कन्दं वन्दे शिवात्मजं तारकासुरहन्तारं मयूरासनसंस्थितं शक्तिपाणिं च देवेशं स्कन्दं वन्दे शिवात्मजं विश्वेश्वरप्रियं देवं विश्वेश्वरतनूद्भवं कामुकं कामदं कान्तं स्कन्दं वन्दे शिवात्मजं कुमारं मुनिशार्दूल मानसानन्तगोचरं वल्लीकान्तं जगद्योनिं स्कन्दं वन्दे शिवात्मजं प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं भक्तप्रियं मदोन्मत्तं स्कन्दं वन्दे शिवात्मजं विशाखं सर्वभूतानां स्वामिनं कृत्तिकासुतं सदाबलं जडाधारं स्कन्दं वन्दे शिवात्मजं स्कन्दषट्कं स्तोत्रमिदं यः पठेत् शृणुयान्नरः वाञ्छितान् लभते तस्य चान्ते स्कन्दपुरं व्रजेत्। इति श्रीस्कन्दषट्कं सम्पूर्णम्।